प्रथमं वयं ध्यानश्लोकान् वदामः। तदभ्यन्तरे अन्येऽपि आगच्छेयुः। समयः अपि जातः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथिता पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे भुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नः पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दना पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशव पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् नानाज्ञानककेसरं हरिकथा सम्बोधना बोधितम् लोके सज्जनषट्पदैरहरः पेवीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसः पश्यन्ति यं योगिनो यस्यान्तम् अविदुःसुरासुरगणः। देवाय तस्मै नमः, देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय। श्रीकृष्णाय वयं नमः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय।
वयं गतवर्गे 16 अध्यायं पठितवन्तः। अधुना 17 अध्यायः पठनीयः। एतस्य नाम अस्ति श्रद्धात्रयविभागयोगः इति। कथं प्रामाणिकं करोति इत्युक्ते शाङ्करभाष्ये आरम्भे एव 16 अध्यायः आसीत् खलु, तस्य 24तम श्लोकम् उक्त्वा शास्त्रस्य एव प्रामाणिकता अस्ति इति अस्मान् बोधयति। तस्मात् शास्त्रं प्रमाणं ते इति अस्ति सः श्लोकः। तेन कारणेन केन कारणेन इति तस्मिन् अध्याये वयं सविस्तरं पठितवन्तः। शास्त्रमेव प्रमाणमस्ति इति कारणेन भगवतः वाक्यमपि एवमेव अस्ति इति कारणेन ततः एव अर्जुनः तत् प्राप्तः। 16 अध्याये भगवता उक्तं शास्त्रमेव प्रमाणमस्ति, तस्मात् शास्त्रं प्रमाणं ते इति तत्र उक्तवन्तः। तत् मनसि निधाय एतस्य अध्यायस्य आरम्भसमये अर्जुनस्य प्रश्नः एव अस्ति। वयं तं श्लोकं पश्यामः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। अर्जुनस्य प्रश्नः एव। तस्मात् वयम् एकवारमपि श्लोकं पठामः। श्लोकस्य अवगमनं पठनं च सम्यक् भवेत्। यदा पूर्वं वयं कृतवन्तः तादृशरीत्या भवन्तः अपि श्लोकम् उच्चैः पठन्तु। तत्र भवतां सङ्गणकं तु म्यूट् मध्ये अस्ति, तदापि उच्चैः पठन्तु। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। तत्र तस्य पदच्छेदः द्रष्टव्यः। क्षम्यतां महोदय, फुल् स्क्रीन् कर्तुं शक्यं वा? किमिति? फुल् स्क्रीन् कर्तुं शक्यं वा? फुल् स्क्रीन् एव कृतवान् अस्मि। अत्र नास्ति वा? न, किं न दृष्टं? किं न दृश्यते? श्लोकं द्रष्टुं न शक्नोति? श्लोकं दृश्यते, परन्तु लघु एव अस्ति।
लघु एव अस्ति वा? न जाने किं हस्तेन योजति चेत् हस्तेन वृद्धिं कर्तुं शक्यते। आम् इदानीं दृश्यते। दृश्यते किल? अस्तु महोदय, उत्तमम्। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। पदच्छेदः कथं भवति? ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धया अन्विताः तेषां निष्ठा तु का कृष्ण सत्त्वम् आहो रजः तमः। कानि पदानि सन्ति तत्र? ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धया अन्विताः तेषां निष्ठा तु का कृष्ण सत्त्वम् आहो रजः तमः इति पदानि सन्ति। तत्र पदार्थः शास्त्रविधिम् इत्युक्ते शास्त्रविधानम् इत्यर्थः। शास्त्रे कथम् उक्त अस्ति तादृशरीत्या इत्यर्थः। शास्त्रे कथम् उक्तं तादृशरीत्या ये सत्त्वरजः सत्त्वरजोयुक्तः अथवा सत्त्वगुणयुक्तः अथवा तमोगुणयुक्तः अथवा रजोगुणयुक्तः के सन्ति अत्र शास्त्रविधिमुत्सृज्य ते कथम् अग्रे गच्छन्ति तेषां मापनं तेषां निश्चयः कथं करणीयः इत्युक्ते शास्त्रविधानमनुसृत्य उत्सृज्य इत्युक्ते परित्यज्य यजन्ते देवानां पूजां ये कुर्वन्ति यजन्ते इत्युक्ते अत्र देवपूजां ये कुर्वन्ति श्रद्धया इत्येव अर्थः। अन्विताः युक्ताः श्रद्धायुक्तं ये कुर्वन्ति तेषां मापनं तेषां चिन्तनं तेषां योजना कुत्र करणीया? निष्ठा स्थितिः तु पुनः का किं भवति इति पृच्छति। कृष्ण हे भगवन् सत्त्वं सत्त्वे भवति वा आहो उत रजः रजसि भवति वा अथवा तमसि भवति वा इति पदार्थः। अन्वयः कथं भवति तस्य? कृष्ण ये शास्त्रविधिमुत्सृज्य श्रद्धया अन्विताः यजन्ते तेषां निष्ठा तु का सत्त्वम् आहो रजः अथवा तमः इति प्रश्नः। अर्जुनः पृष्टवान्, हे भगवन् हे कृष्ण ये श्रद्धया शास्त्रविधिं परित्यज्य यज्ञादिकं कृत्वा इत्युक्ते तादृश अनुष्ठानं ये कुर्वन्ति तेषां स्थितिः कुत्र अस्ति? तत् सात्विकं वा राजसं वा तामसं वा इति तस्य प्रश्नः भवति। हे कृष्ण तात्पर्यं पश्यतु। हे कृष्ण केचन मानवाः शास्त्रविधिं न अनुसरन्ति तथापि
ते श्रद्धया देवादीनां पूजां कुर्वन्ति तेषाम् एषा श्रद्धा कुत्र अन्तर्भवति सत्त्वे उत रजसि उत तमसि इति तस्य प्रश्नः। इदानीं सामान्य चिन्तनं वयं कृतवन्तः। सामान्यतया अर्जुनस्य प्रश्नः शास्त्र अनुसृतमेव शास्त्रविधानं यदस्ति तदनुसृतमेव सर्वं भवति तद् कुतः सः प्राप्तवान् तस्मात् शास्त्रं प्रमाणं ते इति गदाध्याये भगवता उक्तम्। ततः स्वीकृत्य सः पृच्छति ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। साक्षात् प्रश्नः एव अस्ति। तत्र भाष्ये शङ्करभगवत्पादैः किम् उक्तम् इति वयं पश्यामः। ये केचित् अविशेषिताः शास्त्रविधिं शास्त्रविधानं श्रुतिस्मृतिशास्त्रचोदनाम् उत्सृज्य परित्यज्य यजन्ते देवादीन् पूजयन्ते तदपि कथं श्रद्धया आस्तिक्यबुद्ध्या अन्विताः संयुक्ताः सन्तः इति। इत्युक्ते ये जनाः इत्युक्ते साधारणजनाः सामान्यतया अस्मत्सदृशाः ते सर्वे शास्त्रविधि अनुसृतं न कुर्वन्ति। श्रुतिस्मृति शास्त्रादिषु किं किं संविधानम् उक्तमस्ति तत्सर्वं न तद् अविगण्य किन्तु श्रद्धया एव ते कुर्वन्ति। ते आस्तिक्यबुद्ध्या एव कुर्वन्ति। ईश्वरप्राप्तिनिमित्तमेव उत्तमविश्वासेन एव ते कुर्वन्ति। तेषां विषये देवपूजनादिकं ये कुर्वन्ति देवपूजां ये कुर्वन्ति तेषां विषये अत्र कथं वयं योजयितुं शक्नुमः इत्युक्ते ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धयान्विताः इति एवं गृह्यन्ते। ये पुनः कञ्चित् शास्त्रविधिम् उपलभमानाः एव तम् उत्सृज्य अयथाविधि देवादीन् पूजयन्ति ते इह ये शास्त्रविधिमुत्सृज्य यजन्ते इति न परिगण्यन्ते। इत्युक्ते श्रुतिमध्ये वा अथवा स्मृतिमध्ये वा अथवा अन्यत्र कुत्रापि शास्त्रीयरीत्या यत्किमपि उक्तं तत्सर्वम् अज्ञात्वा पूर्विकाः कथं कृतवन्तः इत्युक्ते सम्प्रदायानुसृतं देवपूजादिकं श्रद्धया ये कुर्वन्ति ते तादृशरीत्या ये यज्ञादिकं कुर्वन्ति ते अत्र वयं कुत्र तान् योजयितुं शक्नुमः। शास्त्रविधि अनुसृतं ये पूजादिकं कुर्वन्ति तेषां विषये न उक्तवन्तः। शास्त्रविधिं त्यक्त्वा श्रद्धया ये यज्ञं कुर्वन्ति ते अपि कथं कुर्वन्ति श्रद्धया एव कुर्वन्ति। तस्मात् तान् वयं कुत्र योजयामः। भाष्ये अग्रे कस्मात् इति एकः प्रश्नं पृष्ट्वा ततः वदति श्रद्धया अन्यतत्वविशेषणात् देवादिपूजाविधिपरं किञ्चित् शास्त्रं पश्यन्त एव तत् उत्सृज्य अश्रद्धधानतया
തദ്വിഹിതായാം ദേവാദിപൂജായാം ശ്രദ്ധയാ അന്വിതാഃ പ്രവർത്തന്തെ ഇതി ന ശക്യം കൽപ്പയിതും യസ്മാത് തസ്മാത് പൂർവോക്ത ഏവ യേ ശാസ്ത്രവിധിമുത്സൃജ്യ യജന്തെ ശ്രദ്ധയാന്വിത ഇതി അത്ര ഗൃഹ്യന്തെ. ശ്രദ്ധയാ ഇതി വിശേഷണം കിമർത്ഥമസ്തി തത്ര? ദേവാദി പൂജനം തദപി കിഞ്ചിത് ശാസ്ത്രേഷു ഉക്തമസ്തി ഖലു. തത് തത്ര ഉക്തമിതി കാരണേന വിധി അനുസൃതം ദേവാദി പൂജനം യേ കുർവന്തി ഏതത് ശാസ്ത്രവിധിം ഉത്സൃജ്യ ഇതി കഥനേന വിരുദ്ധം ഭവതി കില ഇതി പ്രശ്നഃ. താദൃശം ചിന്തയിതും ന ശക്നുമഃ ഇതി വദതി. തത്ര സ്പഷ്ടതയാ യേ ശാസ്ത്രവിധിം അവിഗണ്യ ഉത്സൃജ്യ ശ്രദ്ധയാ കുർവന്തി ഇതി തത്ര അർജുനഃ യോജയതി. ശാസ്ത്രവിധാനം അജ്ഞാത്വ പൂർവികാനാം അനുകരണം യേ കുർവന്തി കിന്തു ശ്രദ്ധയാ തേ കുർവന്തി തതേവ അത്ര ഉക്തം ഇതി സ്പഷ്ടതയാ ഭാഷ്യെ ഭഗവാൻ വദതി. അനന്തരമപി ഭാഷ്യമസ്തി തേഷാം ഏവം ഭൂതാനാം നിഷ്ഠാ തു കാ കൃഷ്ണ സത്വം ആഹോ രജഃ തമഃ കിം സത്വം നിഷ്ഠാ അവസ്ഥാനം ആഹോസ്വിത് രജഃ അഥവാ തമഃ ഏതദുക്തം ഭവതി. യാ തേഷാം ദേവാദി വിഷയാ പൂജ സാ കിം സാത്വികി ആഹോസ്വിത് രാജസി ഉത താമസി ഇതി. ഭഗവന്തം അഗ്രേ കഥം പൃച്ഛതി സ കൃഷ്ണ തേഷാം നിഷ്ഠ പൂജാതി കർമ്മണി തേഷാം നിഷ്ഠ കഥം ഭവതി? തത് സത്വഗുണാധിഷ്ഠിതമസ്തി വാ രജോ ഗുണാധിഷ്ഠിതമസ്തി വാ തമോ ഗുണാധിഷ്ഠിതമസ്തി വാ? കേന വിധാനേന തത് ഭവതി? സാത്വികം ഉദ രാജസം അഥവാ താമസികം അസ്തി? കുത്ര തേഷാം അംഗീകാരഃ ഭവതി? തത്ര അഗ്രിമ ശ്ലോകാത് പൂർവം ഭാഷ്യെ വദതി സാമാന്യ വിഷയഃ അയം പ്രശ്നോ ന അപ്രവിഭജ്യ പ്രതിവചനം അർഹതി ഇതി. അർജുനസ്യ ഏഷः പ്രശ്നः യദാ ഭവതി തദാ സ്വാഭാവിക ശ്രദ്ധാ വിഷയെ കർമ്മസംബന്ധി യാ ശ്രദ്ധ അസ്തി ശാസ്ത്ര വിധിതഃ ഭിന്നം തത് ന തത് പൃഥക് കരണം വിനാ തസ്യ ഉത്തരം വക്തും ന ശക്യത്തെ ഇതി വിചിന്യ ഭഗവാൻ അഗ്രിമ ശ്ലോകസ്യ കഥനം കരോതി. വയം അഗ്രിമം ശ്ലോകം പശ്യാമः. ശ്രീഭഗവാനുവാച ത്രിവിധാ ഭവതി ശ്രദ്ധാ ദേഹിനാം സാ സ്വഭാവജ സാത്വികീ രാജസീ ചൈവ താമസീ ചേതി താം ശൃണു. തത്ര സ്പഷ്ടതയാ ഭഗവാൻ തത് പൃഥക് കരോതി ശ്രദ്ധാ വിഷയെ. ശ്രീഭഗവാനുവാച ത്രിവിധാ ഭവതി ശ്രദ്ധാ ദേഹിനാം സാ സ്വഭാവജ സാത്വികീ രാജസീ ചൈവ താമസീ ചേതി താം ശൃണു. ത്രിവിധം ഭവതി ശ്രദ്ധാ കിം കിം കാ കാ ശ്രദ്ധാ ഇതി വദതി. പദച്ഛേദः अस्ति ത്രിവിധാ
ഭവതി ശ്രദ്ധാ ദേഹിനാം സാ സ്വഭാവജ സാത്വികീ രാജസി ച ഏവ. തത്ര ഏവ കേവലം പദച്ഛേദः अस्ति. താമസി ച ഇതി തത്രാപി അസ്തി. താം ശൃണു ഇതി പദാനി. പദാർത്ഥः ത്രിവിധ പ്രകാരത്രയം अस्ति इति वदति. भवति किं प्रकारत्रयं भवति? श्रद्धा केषां? देहिनां मनुष्याणां. ये देहं स्वीकृतवन्तः ये मनुष्याः सन्ति तेषां श्रद्धा त्रिविधं भवति इति भगवान् पृथक् करोति. तत् सा शास्त्रीयसंस्काररहितं स्वभावज स्वभावोत्पन्नम् अस्ति इति वदति. तत् कथं भवति तेषां श्रद्धा? स्वस्य स्वस्य स्वभावः स्वभावतः एव तादृशचिन्तनं तेषां भवति, तादृशकरणं तेषां भवति इति भगवान् स्पष्टं करोति. किं किं? सात्विकी इत्युक्ते सत्त्वगुणं, राजसी रजोगुणं च एव, तामसी तमोगुणं च इति. तां शृणु. भगवान् तद् त्रिविधं कृत्वा तद् किं किम् अस्ति कथम् अस्ति इति शृणोतु इति तं वदति. तस्य श्लोकस्य अन्वयः देहिनां सा स्वभावज श्रद्धा सात्विकी च राजसी च तामसी इति त्रिविधा एव भवति. तां मत्तः शृणु इति अस्माभिः तत्र योजनीयम्. अहं वदामि, भवान् शृणोतु इत्यर्थः. भाष्ये तस्य तात्पर्यं पश्यामः. सामान्यमानवानां तावत् जन्मना एव एका श्रद्धा भवति. सा तावत् त्रिविधा विभक्तुं शक्यते. सत्त्वं रजस् तथा तमः इति. तेषां विषये इत्येव मत्तः शृणोतु. मत्तः इत्युक्ते मम समीपतः इत्यर्थः. त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु. शरीरिणः ये सन्ति, शरीरं ये स्वीकृतवन्तः, तेषां श्रद्धा सात्विकी राजसी तामसी इति भवति. त्रिविधं तत् किं किम् अस्ति तत् अहम् अधुना वदामि इति उक्त्वा भगवान् तस्मिन् विषये विवरणं करोति. भाष्यकारः कथं वदति? त्रिविधा त्रिप्रकारा भवति श्रद्धा. यस्यां निष्ठायां त्वं पृच्छसि देहिनां सा स्वभावजा. जन्मान्तरकृत धर्मादिसंस्कारो मरणकाले अभिव्यक्तिः. तद् स्पष्टतया शृणोतु. जन्मान्तरकृत धर्मादिसंस्कारो मरणकाले अभिव्यक्तिः स्वभावः उच्यते. ततो जाता स्वभावजा. तस्मादेव स्वभावजा इति उक्तम्. सात्विकी सत्त्वनिवृत्ता देवपूजादि विषया. राजसी रजोनिवृत्ता यक्ष राक्षसादि पूजा विषया. तामसी तमोनिवृत्ता प्रेत पिशाच पूज विषया. एवं त्रिविधा ताम उच्यमानां श्रद्धां शृणु अवधारय. सा एवं त्रिविधा भवति. भगवान् तद् त्रिविधम् इति उक्त्वा स्पष्टतया तत्र विवरणं करोति.
यस्य विषये तस्य प्रश्नः आसीत्, यस्याः विषये, श्रद्धायाः विषये, तद् त्रिविधं कथं भवति, कुतः तस्य जन्म भवति, मनुष्याणां जननसन्दर्भे त्रिविधं तद् भवति इति उक्तवन्तः। तद् कुतः तस्य आगमनं, पूर्वजन्मनि यानि कार्याणि तेन कृतानि तत्र सत्कर्मादि कारणेन तस्य बुद्धिसञ्चयः मरणसमये तदेकरूपं प्राप्नोति। 15 अध्याये 7-8 श्लोकेषु एतस्य 7-8 द्वयोः श्लोके एतस्य विषये सम्यक् विवरणम् अस्ति। स्वभावम् इति वदति, एतस्य नाम एव स्वभावः इति वदति। अग्रिमजन्मनि ततः एव तस्य जन्म भवति इति कारणेन स्वभावजा इति वदति। स्वभावतः जन्म प्राप्नोति इति कारणेन स्वभावजा इति वदति। देवादिपूजा सम्बन्ध रूपेण ये तिष्ठन्ति तद् सत्त्वगुणयुक्ताः, सात्विकी इति वदति। अथवा केचन कुबेरादि यक्षाः ये सन्ति, अथवा राक्षसाः ये सन्ति, तेषां पूजनं ये कुर्वन्ति तेषां तद् रजो गुणतः इति वदन्ति। रजः यत्र भवति ततः एव भवति। अन्ये तृतीयाः सन्ति प्रेतादिपूजासम्बन्धिनः, इत्युक्ते तामसिकचिन्तनं कुर्वन्ति इति कारणेन ते तमोगुणयुक्ताः। एवं त्रिविधं तद् अस्ति इति तस्य विषये विवरणं कृतवान्। तत् किं किम् इति त्रिविधमस्ति इत्येव उक्तं, तस्य विषये अग्रे विवरणं करोति। त्रिविधा भवति श्रद्धा देहिनां या स्वभावजः, स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। भगवान भाष्ये स्पष्टं करोति, त्रिविधा त्रिप्रकारा भवति श्रद्धा, यस्यां निष्ठायां त्वं पृच्छसि देहिनां सा स्वभावजा, जन्मान्तरधर्मादिसंस्कारो मरणकाले अभिव्यक्तिः स्वभावः उच्यते। ततो जाता स्वभावजा, सात्विकी सत्त्वनिवृत्ता देवपूजादि विषया, राजसी रजोनिवृत्ता यक्ष राक्षसादि पूजा विषया, तामसी तमोनिवृत्ता प्रेत पिशाच पूजा विषया। एवं त्रिविधाताम् उच्यमानां श्रद्धां शृणु अवधारय। सा एवं त्रिविधा भवति इत्युक्त्वा अग्रिमश्लोके तत्त्रयमपि वदति। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। कथं वदति इति पश्यामः। त्रिप्रकारकम् इति उक्तं, तस्य पदच्छेदः तस्य श्लोकस्य। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयः श्रद्धामयोऽयं, श्रद्धामयः अयं पुरुषो पुरुषः यो यः यच्छ्रद्धः यच्छ्रद्धः
स एव सः सः एव सः इति वदति। किं किं वदति तत्र पदानाम् अर्थः चिन्तनीयः। सत्त्वानुरूपा तेषाम् अन्तःकरणानुरूपं तेषाम् अन्तःकरणं कथमस्ति तदनुसृतं सत्त्वस्य सर्वेषां मानवानां सर्वेषां मानवानां श्रद्धा भवति। भारत, हे अर्जुन, सर्वेषां मानवानां श्रद्धा तु भवत्येव। श्रद्धामयः श्रद्धायुक्ताः अयं पुरुषः मानवः यः यत् श्रद्धायुक्तः यत् श्रद्धायुक्तः यः एव सः सः मानवः स्वयं तद् श्रद्धात्मकः इति अग्रे अपि श्लोकः अस्ति इति कारणेन तत्र स्थगयति। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्ध स एव सः। कथं वदति एतस्य अन्वयः द्रष्टव्यः। भारत, सर्वस्य श्रद्धा सत्त्वानुरूपा भवति। अयं पुरुषः श्रद्धामयः यः यच्छ्रद्धः सः एव सः इति वदति। तात्पर्यं किम् अस्ति तस्य? अर्जुन, एकैकः अपि प्रत्येकं मानवानां श्रद्धा तेषां स्वभावं च प्रदर्शयति। एकैकस्य श्रद्धा कुत्र अस्ति इति तस्य स्वभावतः एव वयम् अवगन्तुं शक्नुमः। सर्वे अपि मानवाः श्रद्धायुक्ताः एव भवन्ति, परन्तु मानवस्य श्रद्धा यत् स्वभावात्मकं भवति तस्य गुणः अपि तत् स्वभावात्मकमेव भवति। मानवस्य स्वभावतः एव तस्य का श्रद्धा अस्ति इति वयम् अवगन्तुं शक्नुमः। कुत्र तस्य श्रद्धा भवति इति कथं वयम् अवगच्छामः? तस्य स्वभावतः तस्य व्यवहारतः एव वयं तदवगन्तुं शक्नुमः। कारणं किं? तस्य कुत्र श्रद्धा अस्ति तदनुसृतमेव तस्य वर्तनं, तस्य स्वभावः, तस्य व्यवहारः अपि भवति। तस्मात् तस्य स्वभावतः एव तस्य श्रद्धा कुत्र अस्ति इति वयम् अवगन्तुं शक्नुमः। भाष्ये भगवत्पादैः किमुक्तम् इति पश्यामः। सर्वेषां श्रद्धा कथं भवति? तेषाम् अन्तःकरणानुसृतं भवति। श्रद्धा कथं भवति? केन प्रकारेण भवति? तादृशरीत्या एव तस्य गुणः अपि भवति इति स्पष्टतां करोति। शङ्करभाष्ये वदति, सत्त्वानुरूपा विशिष्टसंस्कारोपेतान्तःकरणानुरूपा सर्वस्य प्राणिजातस्य श्रद्धा भवति भारत। मनः कथमस्ति तदनुसृतमेव संस्कारतः संस्कृतितः रूपीकरणं भवति अन्तःकरणानुसृतं। सर्वजीविनामपि श्रद्धा ततः एव तस्य स्वभावतः एव तस्य अन्तःकरणानुसृतमेव भवति इति वदति। कथं तद् भवति? स्वस्य चिन्तनानुसृतं, तस्य मनः कथमस्ति तदनुसृतमेव भवति। कथं? यदि एवं ततः किं स्यात् इति उच्यते। श्रद्धामयः श्रद्धाप्रायः अयं पुरुषः संसारी जीवः कथं? या श्रद्धा
യസ്യ ജീവസ്യ യശ്രദ്ധഃ സ ഏവ തച്ഛ്രദ്ധാനുരൂപ ഏവ സഹ ജീവഃ ഇതി സ്പഷ്ടതാം കരോതി. കേന കാരണേന ഏവ ഭവതി ഇതി വദതി. യഹ പുരുഷഃ ദേഹാന്തരം പ്രാപ്നോതി ശ്രദ്ധാമയഃ ഏവ സഹ. ഇത്യുക്തെ ശ്രദ്ധ ഇത്യേവ തസ്യ മുഖ്യഭാവഃ. കേന കാരണേന ഇത്യുക്തെ ജീവഃ കീദൃശരീത്യ അഥവാ ശ്രദ്ധയാ ഭവതി താദൃശരീത്യാ ഏവ സഹ ജീവഃ താദൃശരീത്യാ ഏവ സഹ പ്രാപ്നോതി. പൂർവജന്മനി തസ്യ സംസ്കാരഃ കീദൃശഃ ഭവതി തേന കിം കിം കൃതമസ്തി തദനുസൃതം തസ്മിൻ രൂപീകൃത ഏക സംസ്കാരഃ ഭവതി. തദനുസൃതമേവ സഹ ജീവഃ അഗ്രിമ ജന്മ പ്രാപ്നോതി. തതഃ ച കാര്യേണ ലിംഗേന ദേവാദിപൂജയാ സത്വാദിഷ്ഠ അനുമേയ ഇതി ആഹ. തേന കാരണേന ദേവാദി പൂജാം യേ കുർവന്തി തതഃ സാത്വിക നിഷ്ഠാഃ ഏവ ഭവതി ഇതി ഭഗവാൻ ബോധയതി. ത്രിവിധം ഇതി ഉക്തം. തത്ര ദേവാദിപൂജനം യേ കുർവന്തി തേ കഥം സാത്വികനിഷ്ഠാം പ്രാപ്നുവന്തി, രാക്ഷസാദീനാം യക്ഷാദീനാം പൂജാം യേ കുർവന്തി തേ രാജസികനിഷ്ഠാം പ്രാപ്നുവന്തി, യേ താമസിക രീത്യ പ്രേതാദി പിശാചാദി പൂജാം കുർവന്തി തേ താമസിക നിഷ്ഠാം പ്രാപ്നുവന്തി. തേഷാം കരണാനുസൃതമേവ തേ അഗ്രിമം യത് പ്രാപ്നുവന്തി തത് ഭവതി ഇതി വദതി. അപ്പൊ ദേവാദിപൂജ യേ കൃതവന്തഃ അഥവാ യേ അസ്മിൻ ജന്മനി കുർവന്തി തത് സാത്വികരീത്യ ഏവ തേ കുർവന്തി. തത്രത്യ നൈവേദ്യാദികം ഭവതു, തത്രത്യ പൂജാവിധാനം വാ ഭവതു, തത് സർവം കഥമസ്തി സാത്വിക നിഷ്ഠാപൂർണമസ്തി ഇതി കാരണേന തേ അഗ്രിമ ജന്മനി തേഷാം ശ്രദ്ധ താദൃശി അസ്തി ഇതി കാരണേന തേ താദൃശം ജീവനം ഏവ പ്രാപ്നുവന്തി. തസ്മാത് യേ ദേവപൂജാദികം കുർവന്തി തേ സാത്വിക ജീവനം പ്രാപ്നുവന്തി ഇതി വദന്തി. വയം അഗ്രിമ ശ്ലോകേ തത് സ്പഷ്ടം കരോതി. കഥം യജന്തെ സാത്വികാ ദേവാൻ യക്ഷരക്ഷാംസി രാജസാഃ പ്രേതാൻ ഭൂതഗണാംശ്ചാന്യേ യജന്തെ തമസാ ജനാഃ. ഭഗവാൻ സ്പഷ്ടതയാ ത്രിവിധം കഥം തേഷാം ജന്മ ഭവതി ഇതി വദതി. തേഷാം ശ്രദ്ധാകാരണേന ഏവ തേഷാം നിഷ്ഠാകാരണേന ഏവ തേ കഥം കർമാനുഷ്ഠാനം കൃതവന്തഃ തദനുസൃതം തേഷാം സ്വഭാവഃ ജാതഃ അസ്തി. താദൃശ സ്വഭാവ യുക്താഃ ഇതി കാരണേന താദൃശം ഏവ ജീവനം തേ പ്രാപ്നുവന്തി. തേഷാം ചിന്തനം താദൃശരീത്യാ ഏവ ഭവന്തി. തസ്മാത് ദേവപൂജനം യേ കുർവന്തി തേ കിം പ്രാപ്തവന്തഃ സാത്വികചിന്തനം പ്രാപ്തവന്തഃ. യക്ഷാഃ അഥവാ യക്ഷാനാം പൂജാം യേ കുബേരാദി യക്ഷാഃ യേ സന്തി തേഷാം പൂജനം യേ കുർവന്തി അഥവാ രാക്ഷസാനാം പൂജനം യേ കുർവന്തി ഇത്യുക്തെ രജോഗുണയുക്ത
कर्म कुत्र भवति ते तादृश जीवनं प्राप्नुवन्ति। ये प्रेतपिशाचादीनां पूजादिकं कुर्वन्ति ते तामसिक चिन्तनमेव कुर्वन्ति इति कारणेन ते तादृशजीवनं प्राप्नुवन्ति। तदेव श्लोकं पठामः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। पश्यतु, सात्विकगुणयुक्ताः देवानां यजनं कुर्वन्ति, राजसप्रकृति येषाम् अस्ति ते यक्षराक्षसानां यजनं कुर्वन्ति, तामसस्वभावः येषां भवति ते प्रेतादिभूतगणानां यजनं कुर्वन्ति इति स्पष्टतां कृतवान्। अत्र पदच्छेदः अस्ति यजन्ते सात्विकाः देवान् यक्षरक्षांसि, देवान् यक्षरक्षांसि, राजसाः प्रेतान् भूतगणान् च अन्ये, प्रेतान् भूतगणांश्चान्ये। कथं पदच्छेदः? प्रेतान् भूतगणान् च अन्ये यजन्ते तामसाः जनाः। ये तामसाः जनाः ते प्रेत पिशाचादीनां पूजां कृतवन्तः। यजन्ते इत्युक्ते अत्र कः अर्थः? पूजयन्ति इत्यर्थः। सात्विकाः सत्त्वगुणयुक्ताः देवान् ते केषां पूजनं कुर्वन्ति? देवादीनामेव पूजां कुर्वन्ति। यक्षरक्षांसि, यक्षान् तथा राक्षसान्, राजसाः ते के? तेषां यजनं कुर्वन्ति। यजन्ते यक्षरक्षांसि राजसाः ते रजोगुणयुक्ताः। प्रेतान् भूतगणान् च अन्ये, ये अवशिष्टाः, ये अन्ये सन्ति ते केषां यजनं कुर्वन्ति? प्रेत भूतगणादीनां यजनं ये कुर्वन्ति ते तामसाः, ते तमोयुक्तजनाः मानवाः इति स्पष्टतां कुर्वन्ति। तस्य अन्वयः कथं कुर्मः? सात्विकाः देवान् यजन्ते, राजसाः यक्षरक्षांसि, अन्ये तामसाः जनाः प्रेतान् च भूतगणान् यजन्ते इति अन्वयः। तस्य तात्पर्यं वयम् अवगतवन्तः। ये तावत् सत्त्वगुणयुक्ताः भवन्ति ते देवान् पूजयन्ति। येषां तावत् रजोगुणप्रधानं भवति ते यक्षान् तथा राक्षसान् च पूजयन्ति। ये तु तमोगुणयुक्ताः भवन्ति ते प्रेतान् तथा भूतगणान् पूजयन्ति इत्यर्थः। यजन्ते तस्य भाष्ये भगवत्पादैः एवम् उक्तमस्ति। यजन्ते पूजयन्ति सात्विकाः सत्त्वनिष्ठाः देवान्, यक्षरक्षांसि राजसाः, प्रेतान् भूतगणान् च सप्तमातृकादीन् च अन्ये यजन्ते तामसाः जनाः। अत्र भाष्ये एकं पदमपि अस्ति। सप्तमातॄणां, सप्तमातरः ये सन्ति तेषाम् अथवा भूतगणानाम् अथवा प्रेतगणानां पूजनं ये कुर्वन्ति ते
तामसिकप्रकृति येषामस्ति ते राजसिकप्रकृति येषामस्ति रजोगुणयुक्ताः ते के यक्ष राक्षसादीनां पूजनं ये कुर्वन्ति ते सात्विकाः के सात्विकाः इत्युक्ते सत्त्वगुणयुक्ताः देवपूजनं ये कुर्वन्ति ते इति त्रिविधं तेषां विभजनं कृतवान् पुनः विभाष्ये अस्ति एवं कार्यतो निर्णीतः सत्त्वादिनिष्ठा शास्त्रविद्युत्सर्गे तत्र कश्चित् एव सहस्रेषु देवपूजादितत्परः सत्त्वनिष्ठो भवति बाहुल्येन तु रजोनिष्ठाः तमोनिष्ठाः च एव प्राणिनो भवन्ति कथम् इति तत्र प्रश्नः शास्त्रविधिम् अविगण्य सत्त्वादि अवस्थायां तत्र यद् फलं मिलति तत्र सहस्राधिकजनाः भवन्ति तादृशानां मध्ये एकः एव देवपूजनादिकार्येषु तत्परः भवति इत्युक्ते सात्विकनिष्ठः सात्विकरीत्या देवपूजनादिकार्याणि कुर्वन्ति ते तत्र सहस्रेषु एकः एव इत्युक्ते देवपूजनकारणेन देवपूजनं ये कुर्वन्ति तादृशाः जनाः तेन कारणेन किं भवन्ति सात्विकनिष्ठाः भवन्ति तादृशाः सहस्रेषु एकः एव भवति मनुष्याः कीदृशाः रजोगुणतमोगुणयुक्ताः तत्रैव मनुष्याणां प्रीतिः भवति देवगणे देवपूजनादिकम् अधिकाः न कुर्वन्ति तेषां तत्र श्रद्धा अधिकतया न भवति तेषां श्रद्धा कुत्र भवति तेषां श्रद्धा तु द्वितीयप्रकारे एव भवति इत्युक्ते यक्ष राक्षसादीनां पूजां कुर्वन्ति अथवा तादृशं कृत्वा ते रजोगुणयुक्ताः भवन्ति अथवा प्रेत भूतादीनां पूजनं कृत्वा ते तामसिक गुणयुक्ताः भवन्ति देवाः के भवन्ति देवगुणाः केषां भवति स्पष्टतया उक्तवान् सात्विकगुणयुक्ताः एव देवाः भवन्ति देवगुणयुक्ताः भवन्ति ये सात्विकगुणयुक्ताः देवपूजनादिकार्याणि श्रद्धया ये कुर्वन्ति ते तेषां करणेन एव तेषां चिन्तनकारणेन एव तेषां स्वभावः तादृशः भवति कीदृशः स्वभावः भवति सात्विकस्वभावः भवति तस्मात् यजन्ते सात्विका देवान् इति उक्तवान् अनन्तरं किं भवति यक्षरक्षांसि राजसा ये धनादिकम् इच्छन्ति अथवा रजोगुण प्रधानकार्याणि ये कुर्वन्ति तेषां चिन्तनं तेषां प्रवृत्तिः सर्वमपि रजोगुणयुक्तम् अस्ति इति कारणेन ते राजसाः भवन्ति तृतीयप्रकारकाः ये सन्ति प्रेतान् भूतगणांश्चान्ये ये अवशिष्टाः सन्ति ते प्रेतभूतादिगणानां पूजनं कुर्वन्ति यजन्ते ते कीदृश जनाः भवन्ति तामसाः जनाः ते तामसयुक्ताः जनाः भवन्ति देवगणे के भवन्ति देवाः ये भवन्ति यक्षराक्षसाः ये भवन्ति अथवा तामसिकाः ये भवन्ति त्रिविधं मनुष्याः स्वाभाविकतया
सात्विकरीत्या एव चिन्तनं कुर्वन्ति चेत् सात्विककार्याणि एव कुर्वन्ति चेत् देवगणे भवन्ति ते देवाः इत्येव भवन्ति अथवा रजोगुणयुक्ताः चेत् कुत्र भवन्ति यक्षराक्षसादीनां मध्ये भवति तमोगुणयुक्ताः चेत् प्रेतपिशाचादीनां पूजनं ये कुर्वन्ति तेषां कर्म तादृशरीत्या भवति इति कारणेन तेषां स्वभावः अपि तादृशः भवति ते तस्मिन् तृतीयगणे तामसिकानां गणे ते भवन्ति शाङ्करभाष्ये भगवत्पादैः उक्तं यजन्ते पूजयन्ति सात्विकाः सत्त्वनिष्ठाः देवान् पूजयन्ति इति उक्तवन्तः अनन्तरं यक्षरक्षांसि राजसाः प्रेतान् राजसाः किं कुर्वन्ति यक्षरक्षांसि यजन्ते इति उक्तम् अनन्तरं प्रेतान् भूतगणान् च सप्तमातृकादीन् अन्ये इत्युक्ते अवशिष्टाः के तामसिकाः जनाः तेषां यजनं कुर्वन्ति एवं कार्यतो निर्णीतः सत्त्वादिनिष्ठाः शास्त्रविद्युत्सर्गे तत्र कश्चित् एव सहस्रेषु देवपूजादितत्परः सत्त्वनिष्ठो भवति बाहुल्येन तु रजोनिष्ठाः तमोनिष्ठाः च एव प्राणिनो भवन्ति शास्त्रविधिमनुसृत्य अथवा शास्त्रविधि अभिगण्य अपि तादृशसन्दर्भे सात्विकद्रव्याणि उपयुज्य तादृशवस्तूनि उपयुज्य ये देवपूजनादिकं कुर्वन्ति सहस्रजनानां मध्ये एकः एव तादृश सात्विकगुणयुक्तः भवति अन्ये बहवः अधिकाः जनाः मनुष्याः रजोगुणयुक्ताः अथवा तमोगुणयुक्ताः एव भवन्ति इति तेषां स्वभावानुसृतमेव तेषां कर्मानुसृतमेव पूर्वजन्मनि या संस्कारः या अपूर्वम् इति वदति तादृश संस्कारेण ते स्वयमेव स्वस्य प्रवृत्तिकारणेन स्वस्य कार्यकारणेन स्वस्य चिन्तनकारणेन यत् यत् सम्पादितमस्ति सहस्राधिकजनानां मध्ये एकः एव सात्विकगुणयुक्तः देवगुणयुक्तः देवपूजादिकार्याणि कुर्वन्ति अधिकाः जनाः रक्षांसि अथवा भूतप्रेतपिशाचादीनां पूजनं कुर्वन्तः रजोगुण तमोगुण युक्ताः भवन्ति अधिकाः मनुष्याः इति स्पष्टतया अत्र बोधनं कुर्वन्ति एवं 17 अध्याये श्लोकचतुष्टयं वयम् अधुना दृष्टवन्तः पश्यतु अस्य अध्यायस्य वैशिष्ट्यमपि एवमस्ति स्पष्टं करोति यदा प्रथमं तत्त्वम् उक्त्वा ततः केन कारणेन तादृशं चिन्तनं भवति इति वदति तादृशचिन्तनस्य मूलं तादृशकर्म एव इति वदति तादृशकर्म सः करोति इति कारणेन तादृशजन्म सः प्राप्नोति इति वदति अपो अस्माकं जन्म कारणं किम् इति वदति अस्माकं कर्म एव तस्य कर्मणि कथं वयं परिवर्तनम् आनेतुं शक्नुमः अस्माकं चिन्तनेन एव अन्तःकरणं यदा स्वच्छं भवति तथा अस्माकं प्रगतिः भवति अधिकांशजनाः अपि मनुष्याः तेषां गणे अधिकाः जनाः अपि किम् इच्छन्ति धनमिच्छन्ति राज्यमिच्छन्ति स्थानमिच्छन्ति ते सर्वे तदनुसृतं
धनादिकं ये इच्छन्ति कुबेरादि ये यक्षाः सन्ति तेषां पूजनं कुर्वन्ति अथवा शक्तिं ये इच्छन्ति अथवा राज्यं ये इच्छन्ति सर्वस्य अधिकारं ये इच्छन्ति ते राक्षसयुक्तप्रवृत्तिं कृत्वा तत्सर्वं सम्पादयन्ति ततोपि तामसिकचिन्तनं ये कुर्वन्ति किमपि कर्मणि निरताः न भवन्ति किन्तु सर्वदा अपि जडत्वचिन्तनं ये कुर्वन्ति आलस्ये ये भवन्ति प्रेतभूतादिगणे ये चिन्तनं कुर्वन्ति पूजनं कुर्वन्ति तेषामेव अनुचरणं कुर्वन्ति ते तृतीयगणे तामसिकजनानां गणे भवन्ति अधिकाः मनुष्याः कुत्र भवन्ति राक्षसिक तामसिक चिन्तनं ते कुर्वन्ति इति उक्त्वा अग्रे भगवान् बोधयति किमर्थं तमोगुणतः रजोगुणं प्रति गन्तव्यं रजोगुणतः सत्त्वगुणं प्रति गच्छेत् ततः शास्त्राध्ययनं प्रति गच्छेत् एवं त्रिगुणान् अपि अतिरिच्य तस्य उपरि अस्माभिः किमर्थं गन्तव्यम् इति अस्मिन् अध्याये अस्मान् सम्यक् बोधयति अग्रे अपि वयं श्रद्धया अत्र पठामः तदा अवगन्तुं शक्नुमः तदर्थं जीवने सात्विकचिन्तनं भवितव्यं चेत् किं करणीयं कथं जीवनं करणीयं कीदृशभोजनं करणीयं कीदृशानि वस्तूनि अस्माकम् अन्तरङ्गे वयं प्रेषयामः कीदृशचिन्तनं करणीयम् एकैक इन्द्रियद्वारा अपि कुत्र सम्बन्धः स्थापनीयः तत्र सम्बन्धेन अस्माकं चिन्तनं कथं भवति किं द्रष्टव्यं किं न द्रष्टव्यं किं भोक्तव्यं किं न भोक्तव्यं किम् आघ्रातव्यं किं न आघ्रातव्यं किं स्पृशामः कुत्र स्पर्शनं कुर्मः तत्रैव स्पर्शनं करणीयम् एवं पञ्चेन्द्रियाणां द्वारा वयम् अन्तरङ्गं प्रति विषयान् कथं स्वीकुर्मः तदनुसृतमेव तस्य स्वभावः भवति स्वभावानुसृतमेव तस्य वर्धनमपि भवति तस्य करणमपि भवति इति कारणेन तादृशेषु विषयेषु कथमस्माकं प्रवृत्तिः भवेत् सहस्रशः देवपूजनादिकार्यं कुर्वन्ति तस्मिन् गणे सात्विकगणे वयं कथं भवितुं शक्नुमः तदर्थं किं किं स्वीकरणीयं कथं कथं चिन्तनीयं कानि कार्याणि करणीयानि इत्यादि सविस्तरम् अग्रे वयं द्रष्टुं शक्नुमः अद्य वयम् अत्र उपसंहरामः तत्र एकं शान्तिमन्त्रम् उक्त्वा वयं विरमामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः सर्वेषां धन्यवादाः धन्यवादाः पुनर्मिलामः अग्रिमवर्गे आगच्छन्तु कृपया धन्यवादः महोदय सरस्वती भगिनी धन्यवादः देवेशञ्जी गोपालञ्जी धन्यवादः मिलामः महोदय महोदय पूर्णम् आरोग्यमस्तु इति आमामामामां कासः न गतः धन्यवादः मिलामः धन्यवादः मिलामः पुनः सर्वान् प्रणम्य विरमामि मिलामः